मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम् वेद वेदान्त वेद्याय मेघश्यामलमूर्तये पुंसामोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रतरङ्गाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलम् त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वजनिना धीरोधाराय मङ्गलम् सौमित्रीणां च जानक्य चापबाणशिलारिणे सेव्याय सदा भक्तस्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलम् सादरं शबरीदत्तबलमूलाभिलाषिणी सौलभ्यपरिपूर्णाय शत्रुभिक्ताय मङ्गलम् हनुमत्समवेताय हरीशाभीष्टदायिनी वालिप्रमथनायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतुलङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् आसाद्यनगरीन्दीय अभिषिक्तय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरै मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्।